श्री बुधा शतनामावली ॐ बुधाय नमः ॐ बुधार्चिताय नमः ॐ सौम्याय नमः ॐ सौम्यचित्ताय नमः ॐ शुभप्रदाय नमः ॐ दृढव्रताय नमः ॐ दृढफलाय नमः ॐ श्रुतिजालप्रबोधकाय नमः ॐ सत्यवासाय नमः ॐ सत्यवचसे नमः ॐ श्रेयसाम्पते नमः ॐ अव्ययाय नमः ॐ सोमजाय नमः ॐ श्रीमते नमः ॐ सोमवंशप्रदीपकाय नमः ॐ वेदविदे नमः ॐ वेदतत्त्वज्ञाय नमः ॐ वेदान्तज्ञानभास्कराय नमः ॐ विद्याविचक्षणाय नमः ॐ विदुषे नमः ॐ विद्वत्प्रीतिकराय नमः ॐ ऋजुवे नमः ॐ विश्वानुकूलसञ्चारिणे नमः ॐ विशेषविनयान्विताय नमः ॐ विविधागमसारज्ञाय नमः ॐ वीर्यवते नमः ॐ विगतज्वराय नमः ॐ त्रिवर्गफलदाय नमः ॐ अनन्ताय नमः ॐ त्रिदशाधिपूजिताय नमः ॐ बुद्धिमते नमः ॐ बहुशास्त्रज्ञाय नमः ॐ बलिने नमः ॐ बन्धविमोचकाय नमः ॐ वक्रातिवक्रगमनाय नमः ॐ वासवाय नमः ॐ वसुधाधिपाय नमः ॐ प्रसन्नवदनाय नमः ॐ वरेण्याय नमः ॐ वाग्विलक्षणाय नमः ॐ सत्यवते नमः ॐ सत्यसङ्कल्पाय नमः ॐ सत्यसन्धाय नमः ॐ सदादराय नमः ॐ सर्वरोगप्रशमनाय नमः ॐ सर्वमृत्युनिवारकाय नमः ॐ वाणिज्यनिपुणाय नमः ॐ वश्याय नमः ङ्गिने नमः ॐ वातरोगहृते नमः स्थूलाय नमः ॐ स्थैर्यगुणाध्यक्षाय नमः ॐ स्थूलसूक्ष्माधिकरणाय नमः अप्रकाशाय नमः प्रकाशात्मने नमः ॐ घनाय नमः गगनभूषणाय नमः ॐ विधिस्तुत्याय नमः ॐ विशालाक्षाय नमः ॐ विद्वज्जनमनोहराय नमः ॐ चारुशीलाय नमः ॐ स्वप्रकाशाय नमः ॐ चपलाय नमः ॐ चलितेन्द्रियाय नमः ॐ उदज्मुखाय नमः ॐ मुखासक्ताय नमः ॐ मगदाधिपतये नमः ॐ हरये नमः ॐ सौम्यवत्सरसञ्जाताय नमः ॐ सोमप्रियकराय नमः ॐ महते नमः ॐ सिंहादिरूढाय नमः ॐ सर्वज्ञाय नमः ॐ शिखवर्णाय नमः ॐ शिवशङ्कराय नमः ॐ पीताम्बराय नमः ॐ पीतवपुषे नमः ॐ पीतच्छत्रध्वजाङ्किताय नमः ॐ खड्गचर्मधराय नमः ॐ कार्यकर्त्रे नमः ॐ कलुषहारकाय नमः ॐ अत्रेयगोत्रजाय नमः ॐ अत्यन्तविनयाय नमः ॐ विश्वपावनाय नमः ॐ चाम्पेयपुष्पसङ्काशाय नमः ॐ चारणाय नमः ॐ चारुभूषणाय नमः ॐ वीतरागाय नमः ॐ वीतभयाय नमः ॐ विशुद्धकनकप्रभाय नमः ॐ बन्धुप्रियाय नमः ॐ बन्धमुक्ताय नमः ॐ बाणमण्डलसंश्रिताय नमः ॐ अर्केशानप्रदश् प्रदेशस्थाय नमः ॐ तर्कशास्त्रविशारदाय नमः ॐ प्रशान्ताय नमः ॐ प्रीतिसंयुक्ताय नमः ॐ प्रियकृते नमः ॐ प्रियभाषणाय नमः ॐ मेधाविने नमः ॐ माधवासक्ताय नमः ॐ मिथुनाधिपतये नमः ॐ सुधये नमः ॐ कन्याराशिप्रियाय नमः ॐ कामप्रदाय नमः ॐ घनपलाशाय नमः ॐ शिशङ्कराय नमः ॐ बुधग्रहाय नमः इति श्रीबुधा अष्टोत्तरशतनामावसम्पूर्णम्